ओं गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सेदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामावित्र्यावतु गुरुब्रह्मा गुरुर्विष्णुर्गुरुदेवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे वागीसाद्याः सुमनसः सर्वार्धानामुपक्रमे यन्नत्वा कृतकृत्या स्युः तं नमामि गजाननं। शारदा शारदाम्बोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात् ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवं पास्महे पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् ओष्पदीकृतवारासिम् असकीकृतराक्षसं रामायण महामाला रत्नं वन्दे नीलात्मजम् अंजनानन्दनं वीरं जानकी शोकनाशनं कपीशम् अक्षहन्तारं वन्दे लङ्काभयङ्करम् आमिषीकृतमार्ताण्डं गोष्पदीकृतसागरं तृणीकृतसग्रीवम् आञ्जनेयं नमाम्यहम् उल्लङ्घ्य सिन्धोः सलिलं सलीलं यस्सोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। वैदेहीसहितं सुरद्रमतुले हैमे महामण्डपे मध्ये पुष्पकमासने मनमिये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं वरदादिभिः परिवृतं रामं भजे श्यामलं वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वतलयोः वायव्यादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारास्तु जाम्बवान् मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलं माता रामो मत्पिता रामभद्रो भ्राता रामो मत्सखा राघवेशः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं देवं नैव जाने न जाने नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्री सीतारामाभ्यां नमः। श्री गुरुभ्यो नमः। हरिः ओम्। गच्छता मातुलकुलं भरतेन तथा नघः शत्रुघ्नो नित्यशत्रुघ्नो नीतः प्रीतिपुरस्कृतः सतत्रन्यवसद्भ्राताः सह सत्कारसत्कृतः मातुलेनाश्वपतिना पुत्रस्नेहेन लालितः तत्रापि निवसन्तौ तौ तर्प्यमानौ च कामतः भ्रातरौ स्मरतां वीरो वृद्धं दशरथं नृपं राजापितौ महातेजाः सस्मारप्रोषितौ सुतौ उभौ भरतशत्रुघ्नौ महेन्द्रवरुणोपमौ सर्व एव तु तस्येष्टाः चत्वारः पुरुषर्षभाः स्वशरीराद्विनिवृत्ताः चत्वार इव भावः तेषामपि महातेजा रामो रतिकरः पितुः स्वयंभूरिव भूतानां बभूव गुणवत्तरः स हि देवैरुदीर्ण्यस्य रावणस्य वधार्धिभिः अर्धितो मानुषे लोके जज्ञे विष्णुः सनातनः कौसल्या सुशुभेतेन पुत्रेणामित तेजसा यथावरेण देवानाम् अदितिर्वज्रपाणिना स हि रूपोपपन्नश्च वीर्यवाननसूयकः भूमावनुपनमः सूनुः गुणैर्दशरथोपमः स तु नित्यं प्रसन्तात्मा मृदुपूर्वं तु भाषते उच्यमानोऽपि पुरुषं नोत्तरं प्रतिपद्यते कथञ्चिदुपकारेण कृतेनैकेन तुष्यति न स्मरत्यपकाराणां शतमप्यात्मवत्तया शीलवृद्धैः ज्ञानवृद्धैः वयोवृद्धैश्च सज्जनैः कथयन्नास्तवै नित्यम् अस्त्रयोगान्तरेष्वपि बुद्धिमान् मधुराभाषी पूर्वभाषी प्रियं वदः वीर्यवान्न च वीर्येण महता स्वेन विस्मितः न चावृतकथो विद्वान् वृद्धानां प्रतिपूजकः
अनुरक्तप्रजाभिश्च प्रजाश्चाप्यनुरञ्जते सामक्रोशो जितक्रोधो ब्राह्मणप्रतिपूजकः दिवानुकम्पी धर्मज्ञो नित्यं प्रग्रहवान् शुचिः कुलोचितमतिः क्षात्रं धर्मं स्वं बहुमन्यते परया कीर्त्या महत्स्वर्गफलं ततः नाश्रेयसि रतो विद्वान् न विरुद्ध कथारुचिः उत्तरोत्तरयुक्तौ च वक्ता वाचस्पतिर्यथा अरोगस्तरुणो वाग्मी वपुष्मान् देशकालवित् लोके पुरुषसारज्ञः साधुरेको विनिर्मितः स तु श्रेष्ठैर्गुणैर्युक्तः प्रजानां पार्थिवात्मजः वहिश्चर इव प्राणो बभूव गुणतः प्रियः सम्यग्विद्याव्रतस्नातो यथावत्साङ्गवेदविदु विश्वस्त्रे च पितुः श्रेष्ठो बभूव भरताग्रजः कल्याणाभिजनः साधुः अदीनः सच्चवाग्रुजुः वृद्धैरभिविनीतश्च द्विजैर्धर्मार्धदर्शिभिः धर्मकामार्धतत्त्वज्ञः स्मृतिमान् प्रतिभानना लौकिके समयाचारे कृतकल्पो विशारदः निभृतः संवृताकारो गुप्तमन्त्रः सहायवान् अमोघक्रोधहर्षश्च त्यागसंयमकालवित् दृढभक्तिस्थितप्रज्ञो नासद्ग्राही न दुर्वचाः निस्तन्ध्रिरप्रमत्तश्च स्वदोष परदोषविद् शास्त्रज्ञश्च कृतज्ञश्च पुरुषान्तरकोविदः यः प्रग्रहानुग्रहयो यथा न्यायं विचक्षणः सत्सङ्ग्रहप्रग्रहणे स्थाविन्निग्रहस्य च अयः कर्मण्युपायज्ञः सन्दृष्टव्ययकर्मविद् श्रेष्ठं शास्त्रसमूहेषु प्राप्तो व्यामिश्रकेषु च अर्धधर्मौ च संगृह्य सुखतन्त्रो न चालसः वैहारिकानां शिल्पानां विज्ञातार्धविभागविद् आरोहे विनये चैव युक्तो वारणवाजिनां धनुर्वेदविदां श्रेष्ठो लोकेति रथसम्मतः अभियाता प्रहर्ता च सेनानयविशारदः अप्रदृश्यश्च संग्रामे क्रुद्धैरपि सुरासुरैः अनसूयोजितक्रोधो न तृप्तो न च मत्सरी न चावमन्तभूतानां न च कालवशानुगः एवं श्रेष्ठगुणैर्युक्तः प्रजानां पार्थिवात्मजः सम्मतस्त्रिषु लोकेषु वसुधाया क्षमागुणैः बुद्ध्या बृहस्पते तुल्यो वीर्येणापि सचीपतेः तथा सर्वप्रजाकान्तैः प्रीतिसञ्जननैस्पितुः गुणैर्विरुचुरे रुरुचे रामो दीप्तसूर्य इवांशुभिः तमेवं व्रतसम्पन्नम् अप्रदृश्यपराक्रमं लोकपालोपमं नादम् अकामयतमेदिनी एतैस्तु बहुभिर्युक्तं गुणैरनुपमैः सुतं दृष्ट्वा दशरथो राजा चक्रे चिन्तां परन्तपः अधराज्ञो बभूवैवं वृद्धस्य चिरजीविनः प्रीतिरेषा कथं रामो राजा स्यान्मयि जीवति एषा ह्यस्य परा प्रीतिः हृदि सम्परिवर्तते कदा नाम सुतं द्रक्ष्याम्यभिषिक्तम् अहं प्रियं वृद्धिकामो हि लोकस्य सर्वभूतानुकम्पनः मत्तप्रियकरो लोके पर्जन्य इव वृष्टिमान् यमशक्रसमो वीर्ये बृहस्पतिसमो मतौ महीधरसमो धृत्यां मत्तश्च गुणवत्तरः महीमः इमां कृत्स्नाम् अधितिष्ठं तमात्मजम् अनेन वयसा दृष्ट्वा यथा स्वर्गमवाप्नुयाम इत्येतैर्विविधैस्तैस्त्रैः अन्यपार्थिवदुर्लभैः शिष्टैरपरिमेयैश्च लोकोत्तरैर्गुणैः तं समीक्ष महाराजो युक्तं समुदितैः शुभैः निश्चित्य सचिवैः पार्थं युवराजम् अमन्यता दिव्यन्तरिक्षे भूमौ च घोरमुत्पादजं भयं सञ्चचक्षे च मेधावी शरीरे चात्मनो जरां पूर्णचन्द्राननस्याद्धः शोकापनुदमात्मनः लोके रामस्य बुबुधे सम्प्रयत्वं महात्मनः आत्मवश्च प्रजानाञ्च श्रेयसे च प्रियेण च प्राप्तकालेन धर्मात्मा भक्त्या त्वरितवान् नृपः
नानानगरवास्तव्यान् पृथक् जानपदानपि समानि नानमेदिन्याः प्रधानान् पृथिवीपतीन् न तु केकयराजानं जनकं वानराधिपः त्वरया चानयामास पश्चात्तौ श्रोष्यतः प्रियं तान् वेस्मनानाभरणे यदार्हं प्रतिपूजितान् तदर्शालङ्कृतो राजा प्रजापतिरिव प्रजाः अधोपविष्टे नृपतौ तस्मिन् परबलार्दने ततः प्रविविशुस्शेषा राजानो लोकसंहिताः अध राजवितीर्णेषु विदेश्वासनेषु च राजानमेवाभिमुखा निषेधुर्नियता नृपाः सलब्धमानैर्विनयान्वितैर्नृपैः पुरालयैर्जानपदैश्च मानवैः उपोपविष्टैर्नृपतिर्वृतो बभौ सहस्रचक्षुभवानि वामरैः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे प्रथमः सर्गः। एतत्फलं रामचन्द्रार्पणमस्तु। ततः परिषदं सर्वाम् आमन्त्र्य वसुधाधिपः हितमुद्धर्शनं चैवम् उवाच प्रथितं वचः दुन्दुभिस्वनकल्पेन गम्भीरेणानुनादिना स्वरेण महता राजा जीमूत इव नादयन् राजलक्षणयुक्तेन कान्तेनानुपमेन च उवाच रसयुक्तेन स्वरेण नृपतिः नृपान् विदितं भवतामेतत् यथा मे राज्यमुत्तमं पूर्वकैर्मम राजेन्द्रैः मतवत्परिपालितं सोऽहमिक्ष्वाकुभिर्सर्वैः नरेन्द्रैः परिपालितं श्रेयसा योक्तु कामोऽस्मि सुकारहमखिलं जगत् मयास्याचरितं पूर्वैः पन्थानमनुगच्छत प्रजा नित्यमनिन्द्रेण यथाशक्त्यभिरक्षिताः इदं शरीरं कृत्स्नस्य लोकस्य चचराहितं पाण्डुरस्यात पत्रस्याच्छायायां जरितं मया प्राप्य वर्षसहस्राणि बहून्यायूंषि जीवतः जीर्णस्यास्य शरीरस्य विश्रान्तिमभिरोचये राजप्रभावजुष्टां हि दुर्वहाम् अजितेन्द्रियैः परिश्रान्तोऽस्मि लोकस्य गुर्वीं धर्मदुरं वहन् सोऽहं विश्रममिच्छामि पुत्रं कृत्वा प्रजाहिते सन्निकृष्टानि मान् सर्वान् अनुमान्य द्विजर्षभान् अनुजातो हि मां सर्वेः गुणैज्येष्टो ममात्मनः पुरन्दरसमो वीर्ये रामः परपुरं जयः तं चन्द्रमिव पुष्येन युक्तं धर्मभृतां वरं यौवराज्ये नियोक्तास्मि प्रीतः पुरुषपुङ्गवम् अनुरूपसवैनाथो लक्ष्मीवान् लक्ष्मणाग्रजः त्रैलोक्यमपि नाथेन येन स्यान्नाथवत्तरम् अनेन श्रेयसा सद्यः संयोज्यैव इमां महीं गतक्लेशो भविष्यामि सुते तस्मिन् निवेश्य वै यदीदं मेनुरूपार्थं मया साधु सुमन्त्रितं भवन्तो मेनु मन्यन्तां कथं वा करवाण्यहम् यद्यप्येषा मम प्रीतिः हितमन्यद्विचिन्त्यताम् अन्या मध्यस्थचिन्ता हि विमर्दाभ्यधिकोदया इति ब्रुवन्तं मुदिताः पत्यवन्नन्दन् नृपं वृष्टिमन्दं महामेघं नर्दन्त इव बर्हिणः स्निग्धोऽनुवादी संजज्ञे तत्र हर्षसमीरिवः जनौघोर्धुष्ट सन्नादो विमानं कम्पयन्निव तस्य धर्मार्थविदुषो भावमाज्ञाय सर्वतः ब्राह्मणा जनमुख्याश्च पौरजानपदैः सह समेत्य मन्त्रयित्वा तु समतां गतबुद्धयः ऊचुश्च मनसा ज्ञात्वा वृद्धं दशरथं नृपम् अनेन वर्षसहस्रो वृद्धस्त्वमपि पार्थिव सरामं युवराजानम् अभिषिञ्चस्व पार्थिवम् इच्छामो हि महाबाहुं रघुवीरं महाबलं गजेन महता यान्तं रामं छत्रावृताननम् इति तद्वचनं श्रुत्वा राजा तेषां मनःप्रियम् अजानन्निव जिज्ञासुः इदं वचनमब्रवीत् श्रुत्वैव वचनं यन्मे राघवं प्रतिमिच्छथा राजानः संशयोऽयं मे
किमदं ब्रूततत्त्वतः कथन्नु मयि धर्मेण पृथिवीम् अनुशासति भवन्तो द्रष्टुमिच्छन्ति युवराजं ममात्मजं ते तमूचुर्महात्मानं पौरजानपदैः सह बहवो नृपकल्याणा गुणाः पुत्रस्य सन्ति ते गुणान् गुणवतो देवकल्पस्य धीमतः प्रियावानन्दनान् कृत्स्नान् प्रवक्ष्यामोऽद्य तान् शृण् दिव्यैर्गुणैः शक्रसमो रामः सत्यपराक्रमः इक्ष्वाकुभ्योऽपि सर्वेभ्यो ह्यतिरिक्तो विशाम्पति रामः सत्पुरुषो लोके सत्यधर्मपरायणः साक्षाद्रामाद्विनिर्वृत्तो धर्मश्चापि श्रिया सह प्रजासुखत्वे चन्द्रस्य वसुधाया क्षमा गुणैः बुद्ध्या बृहस्पतेस्तुल्यो वीर्ये साक्षात् सजीपतेः धर्मज्ञः सत्यसन्धश्च शीलवाननुसूयकः क्षान्तः सान्त्वयिता श्लक्ष्णः कृतज्ञो विजितेन्द्रियः मृदुश्च स्थिरचित्तश्च सदा भव्यो न सूयकः प्रियवादी च भूतानां सत्यवादी च राघवः बहुश्रुतानां वृद्धानां ब्राह्मणानाम् उपासिता तेनास्येहातुलात् कीर्तिः ते यशस्तेजश्च वर्धते देवासुरमनुष्याणां सर्वास्त्रेषु विशारदः सम्यग्विदा व्रतस्नातो यथावत् साङ्गवेदविदु गान्धर्वे च भुवि श्रेष्ठो बभूव भरताग्रजः कल्याणाभिजनः साधुः आदीनात्मा महामतिः द्विजैरभिविनीतश्च श्रेष्ठैर्धर्मार्धनैपुणैः यथा व्रजति सङ्ग्रामं ग्रामार्धे नगरस्य वा गत्वा सौमित्रिसहितो नाविजित्य निवर्तते सङ्ग्रामात् पुनरागम्य कुञ्जरेण रथेन वा पौरान् स्वजनवन्नित्यं कुशलं परिपृच्छति पुत्रैष्वग्निषु दारेषु प्रेष्य शिष्यगणेषु च निखिलेनानुपूर्वाच्च पिता पुत्राणि पौरसान् शुश्रूषन्ते च वशिष्याः कच्चित् कर्मसु दंशिताः इति वः पुरुषव्याघ्रः सदा रामोऽभिभाषते व्यसनेषु मनुष्याणां वृषं भवति दुःखितः उत्सवेषु च सर्वेषु पितेव परितुष्यति सत्यवादी महेश्वासो वृद्धसेवी जितेन्द्रियः स्मितपूर्वाभिभाषी च धर्मं सर्वात्मनाश्रितः सम्यग्योक्तात् श्रेयसाञ्च न विगृह्य कदा रुचिः उत्तरोत्तरयुक्तौ च वक्ता वाचस्पतिर्यथा शुभ्रूरायत ताम्राक्षः साक्षाद्विष्णुरिव स्वयं रामो लोकाभिरामोऽयं शौर्यवीर्यपराक्रमीः प्रजापालनतत्त्वज्ञो नरागोपहतेन्द्रियः शक्तस्त्रैलोक्यमप्येको भोक्तुं किन्नु महीमिमां न्यास्य क्रोधप्रसादश्च निरर्धोऽस्ति कदाचन हन्त्येव नियमाद्वध्यान् अवध्ये न च कुप्यति युनक्त्यर्ध्यैः प्रहृष्टश्च तम् असौ यत्र तुष्यति शान्तैः सर्वप्रजाकान्तैः प्रीतिसञ्जननैः वृताम् गुणैर्विरुचुरे रामो दीप्तसूर्य इवांशुभिः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं लोकपालोपमं नाथम् अकामयतमेदिनी वत्सश्रेयसि जातस्ते दृष्ट्यासौ तव राघव दृष्ट्या पुत्रगुणैर्युक्तो मारीच इव काश्यपः बलमारोग्यमायुश्च रामस्य विदितात्मनः देवासुरमनुष्येषु सगन्धर्वो रगेषु च आशंसते जनः सर्वो राष्ट्रे पुरवरे तथा अभ्यन्तरश्च बाह्यश्च पौरजानपदो जनः स्त्रियो वृद्धास्तरुण्यश्च सायं प्रातः समाहिताः सर्वान् देवान् नमस्यन्ति रामस्यार्धे यशस्विनः तेषामायाचितं देवं त्वत्प्रसादात् समुद्यतां राममिन्दीवरस्यामं सर्वशत्रुनिबर्हणं पश्यामो यौवराज्यस्थं तव राजोत्तमात्मजं तं देवोपममात्मजन्ते सर्वस्य लोकस्य हिते निविष्टं हिताय नः क्षिप्रमुदारजुष्टं मुदाभिषेक्तुं वरदत्वमर्हसि। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे
द्वितीयसर्गः एतत्फलं रामचन्द्रार्पणमस्तु। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितः